सर्वेभ्यो नमो नमः। सर्वेषां छात्राणाम् अस्मिन् CBSE संस्कृतशिक्षणे स्वागतम् अभिनन्दनम्। छात्राः, अद्य वयं शेमुषी द्वितीयः भागः इति 10वीं कक्षायाः संस्कृतपाठ्यपुस्तकस्य 6ठं पाठं पठामः। अस्य पाठस्य शीर्षकम् अस्ति सुभाषितानि। छात्राः, अस्मिन् भागे वयम् अस्य पाठस्य विवेचनं पश्यामः। तर्हि आगच्छन्तु वयं पाठं प्रति चलामः। सर्वप्रथमं पाठपरिचयः। संस्कृतस्य कृतीनां येषु पद्येषु पद्यांशेषु वा सार्वभौमसत्यं मार्मिकरूपेण प्रस्तुतं तानि पद्यानि सुभाषितानि कथ्यन्ते। अर्थात् संस्कृतभाषायाः यः कृतयः सन्ति तासु कृतिषु यानि पद्यानि उपलब्धानि सन्ति येषु पद्येषु सार्वभौमसत्यं वर्णितमस्ति। एतादृशं सत्यं यत् कदापि परिवर्तनं न भवति तत् सत्यं सार्वभौमसत्यम् इति कथ्यते। एतादृशानि पद्यानि सुभाषितानि कथ्यन्ते। प्रस्तुते पाठे तादृशानां 10 पद्यानां संग्रहो अस्ति। एतानि पद्यानि विविधेभ्यः संस्कृतग्रन्थेभ्यः सङ्कलितानि सन्ति। एतेषु पद्येषु परिश्रमस्य महत्त्वं, क्रोधस्य दुष्प्रभावः, सर्वेषां वस्तूनाम् उपादेयता, बुद्धेः विशेषता इत्यादयः विषयाः समाविष्टाः सन्ति। विद्यार्थियों, ऐसा सत्य जो कभी परिवर्तित नहीं होता है उसे सार्वभौम सत्य कहते हैं। और संस्कृत की जो पुस्तकें हैं उनके जो पद्य हैं या श्लोक हैं उन पद्यों में जहाँ पर सार्वभौम सत्य का वर्णन किया गया है ऐसे पद्य सुभाषित कहलाते हैं। सुभाषित शब्द में सु उपसर्ग और भाषितानि ये 2 पद हैं। सु उपसर्ग अर्थात शोभनानि, सु उपसर्ग का अर्थ होता है शोभनानि। भाषितानि अर्थात वचनानि, शोभनानि वचनानि सुभाषितानि कथ्यन्ते। इस पाठ में ऐसे 10 पद्यों का संग्रह किया गया है। ये पद्य अलग अलग संस्कृत के ग्रंथों से संकलित किए गए हैं। इन पद्यों में परिश्रम का महत्व, क्रोध का दुष्प्रभाव अर्थात बुरा प्रभाव, क्रोध का क्या बुरा प्रभाव हमारे ऊपर होता है इसका वर्णन किया गया है। सभी वस्तुओं की उपादेयता, संसार की सारी वस्तुएं उपयोगी हैं, कोई भी वस्तु अनुपयोगी नहीं है ऐसा इसमें पद्यों में बताया गया है। साथ ही साथ बुद्धि की विशेषता आदि विषयों का इन श्लोकों में समावेश किया गया है। 6ठः पाठः सुभाषितानि। तर्हि सर्वप्रथमम् अस्माकं प्रथमं पद्यमस्ति आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः नास्ति उद्यमसमो बन्धुः कृत्वा यं नावसीदति। पुनरेकवारं मया साकं वदन्तु सर्वे, उच्चारणं कुर्वन्तु। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः नास्त्युद्यमसमो बन्धुः कृत्वा यं नावसीदति। तर्हि छात्रा, सर्वप्रथमं वयम् अस्य श्लोकस्य पदच्छेदं पश्यामः। अत्र पदानि सन्ति आलस्यं हि मनुष्याणां शरीरस्थः महान् रिपुः नास्ति उद्यमसमः बन्धुः कृत्वा यं न अवसीदति। छात्राः, अधुना वयम् अस्य श्लोकस्य क्लिष्टपदानाम् अर्थं ज्ञास्यामः। शरीरस्थः अर्थात शरीर में स्थित, देह स्थितः, रिपुः अर्थात शत्रुः, नास्ति उद्यम समोह अत्र संधि अस्ति, नास्ति उद्यम समोह, नास्ति उद्यम समोह अत्र यण संधि अस्ति। उद्यमः अर्थात परिश्रमः, बंधु अर्थात भ्राता,
न अवसीदति अर्थात दुखी न भवति। अधुना अन्वयं पश्यामः। श्लोकस्य अन्वयम् अर्थम अवगत्य वयम् अन्वयं कुर्मः। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः भवति। उद्यमसमो बन्धुः नास्ति यं कृत्वा मनुष्यः न अवसीदति। अर्थात आलस्यम एव मनुष्याणां मानवानां सर्वेषां जनानां शत्रुः भवति। आलस्यं सामान्यः शत्रुः न भवति। आलस्यं शरीरस्थः शत्रुः भवति। शरीरस्थः अर्थात शरीरे एव स्थितः शत्रुः भवति। वयं सर्वे जानीमः संसारस्य ये शत्रवः सन्ति, अस्माकं रिपवः सन्ति, ते अस्माकं समक्षे सन्ति, बहिः सन्ति। वयं तान् द्रष्टुं शक्नुमः, वयं तान् अवगन्तुं शक्नुमः। परन्तु आलस्यम् एतादृशः शत्रुः अस्ति यः अस्माकं शरीरे एव स्थितः भवति। एतत् विपरीतम् उद्यमसमः बन्धुः नास्ति। उद्यम अर्थात परिश्रमेण समः कोऽपि बन्धुः नास्ति, कोऽपि भ्राता नास्ति, कोऽपि बान्धवः नास्ति। यं परिश्रमं कृत्वा मनुष्यः कदापि दुखी न भवति। आलस्य मनुष्यों के शरीर में बैठा हुआ बहुत बड़ा शत्रु होता है, दुश्मन होता है। नास्ति उद्यम समो बंधु, इसके विपरीत परिश्रम के समान कोई दूसरा भाई, बंधु या सहायता करने वाला नहीं होता है। यम कृत्वा अर्थात जिस परिश्रम को करके मनुष्य न अवसीदति, मनुष्य कभी भी दुखी नहीं होता है। अधुना अस्य श्लोकस्य अर्थं पुनरेकवारं पश्यन्तु। आलस्य ही मनुष्य के शरीर में बैठा हुआ सबसे बड़ा शत्रु होता है। परिश्रम के समान कोई भाई नहीं होता जिसे करके मनुष्य कभी दुखी नहीं होता। छात्राः भवन्तः सर्वे अत्र पश्यन्तु। अयं बालकः आलस्यं करोति। अस्मिन् बालके आलस्यं स्थितः अस्ति। अतः अयं बालकः कामपि प्रगतिं कर्तुं न शक्नोति। स जीवने अग्रे किमपि प्राप्तुं न शक्नोति। परन्तु एषा बालिका परिश्रमं करोति, एषा बालिका श्रमं करोति, अतः एषा सफला भवति। अधुना वयम् अस्मात् श्लोकात् प्रश्नान् पश्यामः। प्रथमः प्रश्नः अस्ति महान् रिपुः कः? महान् रिपुः कः? श्लोकानुसारम् अस्य उत्तरम् अस्ति आलस्यं। वयं सर्वे अत्र दृष्टवन्तः आलस्यम् एव मनुष्याणां शरीरस्थः शत्रुः भवति। अतः आलस्यम् अस्य उत्तरम् अस्ति। आलस्यं केषां शत्रुः भवति? मनुष्याणाम्। आलस्यं हि मनुष्याणाम्, एतदनुसारं मनुष्याणां शत्रुः भवति आलस्यं। महान् रिपुः अत्र विशेष्य पदं किम्? अनयोः पदयोः विशेष्य पदं किं भवति अस्ति? एकं पदं भवति विशेषणम्, एकं पदं भवति विशेष्ये। विशेषणं यस्य पदस्य विशेषतां प्रकटयति तत्पदं विशेष्यपदं भवति। महान् इति विशेषणपदम् अस्ति। एतत् पदं रिपुः इति पदस्य विशेषतां प्रकटयति, अतः रिपुः इति अत्र विशेष्यपदम् अस्ति। दुखी न भवति इति अर्थे किं क्रियापदं प्रयुक्तम्? दुखी न भवति इस अर्थ में कौन सा क्रियापद आया है? तर्हि वयम् अत्र दृष्टवन्तः न अवसीदति, अस्य अर्थः भवति दुखी न भवति। अतः न अवसीदति इति क्रियापदम् अस्य उत्तरमस्ति, समानार्थकं क्रियापदम् अस्ति। वयम् अग्रे चलामः। द्वितीये श्लोके गुणी गुणं वेत्ति न वेत्ति निर्गुणो, बली बलं वेत्ति न वेत्ति निर्बलः, पिको वसन्तस्य गुणं न वायसः, करी च सिंहस्य बलं न मूषकः। पुनरेकवारं। गुणी गुणं वेत्ति न वेत्ति निर्गुणो, बली बलं वेत्ति न वेत्ति निर्बलः, पिको वसन्तस्य गुणं न वायसः, करी च सिंहस्य बलं
न मूषकः। पदच्छेदः गुणी गुणं वेत्ति न वेत्ति निर्गुणः। बली बलं वेत्ति न वेत्ति निर्बलः। पिकः वसन्तस्य गुणं न वायसः। करी च सिंहस्य बलं न मूषकः। छात्रः शब्दार्थान् वयं पश्यामः। वेत्ति इति क्रियापदं पुनः पुनः अत्र प्रयुक्तमस्ति। अत्र पश्यन्तु वेत्ति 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 वेत्ति। वारचतुष्टयम् अत्र वेत्ति इति क्रियापदं प्रयुक्तं। वेत्ति इति क्रियापदस्य अर्थः भवति जानाति। वायसः अर्थात् काकः, करी गजः, बलि अर्थात् बलवान्। अधुना वयम् अस्य श्लोकस्य अन्वयं पश्यामः। गुणी गुणं वेत्ति निर्गुणः न वेत्ति। यः गुणी भवति गुणवान् भवति स व्यक्तिः एव गुणं जानाति, गुणस्य महत्त्वं जानाति। बली बलं वेत्ति निर्बलः न वेत्ति। यः बली अर्थात् बलवान् भवति स एव बलस्य महत्त्वं जानाति, निर्बलः बलस्य महत्त्वं न जानाति। एवमेव वसन्तस्य गुणं पिकः वेत्ति वायसः न वेत्ति। एवं प्रकारेण एव वसंत ऋतोः किं महत्त्वं भवति इति पिकः एव जानाति, वायसः न जानाति। तथैव सिंहस्य बलं करी अर्थात् गजः जानाति, मूषकः न जानाति। पुनरेकवारं, गुणवान व्यक्ति ही गुण को जानता है, निर्गुण नहीं जानता है। बलवान व्यक्ति ही बल को जानता है, निर्बल व्यक्ति नहीं जानता है। अर्थात बल के महत्व को बलवान व्यक्ति ही समझ सकता है। वसंत ऋतु के महत्व को कोयल ही समझ सकती है, कौवा वसंत ऋतु के महत्व को नहीं समझता है। इसी प्रकार जो सिंह के बल को हाथी ही जान सकता है, मूषक उसके बल का अनुमान नहीं लगा सकता है। हम इसका अभिप्राय इस प्रकार से समझ सकते हैं कि जो व्यक्ति जिसका अधिकारी होता है या जो वस्तु या जो गुण जिस व्यक्ति के पास होता है वही उसका महत्व जान सकता है। अन्य व्यक्ति अन्य उस वस्तु से या उस गुण से हीन व्यक्ति उस वस्तु अथवा गुण का महत्व नहीं जान सकता है। पुनरेकवारं अर्थम पश्यन्तु। गुणवान व्यक्ति ही गुण को जानता है, गुणहीन व्यक्ति नहीं जानता। बलवान व्यक्ति ही बल को समझता है परंतु कमज़ोर नहीं समझता। वसंत के गुण यानी महत्व को कोयल ही जानती है, कौवा नहीं। इसी प्रकार सिंह के बल को हाथी जानता है, चूहा नहीं। कहने का अभिप्राय यह है कि महत्व को केवल उसका अधिकारी ही समझ सकता है। छात्रः अत्र पश्यन्तु। यथा अस्मिन् चित्रे एषः गजः चिन्तयति, अहो अयं सिंहः कियत् बलवान् अस्ति। अतः अयं गजः सिंहस्य बलस्य अनुमानं कर्तुं शक्नोति, परन्तु मूषकः तस्य बलस्य अनुमानं कर्तुं न शक्नोति। अधुना प्रश्नः, वसन्तस्य गुणं कः न जानाति। प्रथमः प्रश्नः अस्ति, वसन्तस्य गुणं कः न जानाति। तर्हि वयं श्लोके पठितवन्तः पिको वसन्तस्य गुणं न वायसः। तर्हि कः न जानाति। अस्मिन् प्रश्ने प्रश्नमस्ति वसन्तस्य गुणं कः न जानाति, अतः अस्य उत्तरमस्ति न वसन्तस्य गुणं वायसः न जानाति, मूषकः इति न वायसः। अस्य उत्तरमस्ति वायसः। तथैव करी कस्य बलं जानाति, सिंहस्य बलं जानाति। अस्य प्रथम प्रश्नस्य उत्तरमस्ति वायसः। करी कस्य बलं जानाति, सिंहस्य बलं जानाति। गजः इति पदस्य समानार्थकं पदं किम्। गजः इति पदस्य समानार्थकं पदमस्ति करी। बलवान् इति पदस्य विलोम पदं किम्। बलवान् इति पदस्य विलोम पदमस्ति निर्बलः। अग्रे चलामः। निमित्तमुद्दिश्य हि अप्रकोप्यते
ध्रुवं स तस्यापगमे प्रसीदति अकारणद्वेषी मनस्तु यस्य वै कथं जनस्तं परितोषयिष्यति निमित्तमुद्दिश्य हि अप्रकुप्यति ध्रुवं स तस्यापगमे प्रसीदति अकारणद्वेषी मनस्तु यस्य वै कथं जनस्तं परितोषयिष्यति। सर्वप्रथमं पदच्छेदः निमित्तम् उद्दिश्ये हि यः प्रकुप्यति ध्रुवं स तस्य अपगमे प्रसीदति अकारणद्वेषी मनः तु यस्य वै कथं जनः तं परितोषयिष्यति। शब्दार्थः निमित्तम अर्थात कारणम, प्रकुप्यति अर्थात क्रोधम करोति, ध्रुवम निश्चयेन ही, प्रसीदति अर्थात प्रसन्नः भवति, अपगमे दूरम जाते, अकारण द्वेषी कारणम विना ही यह शत्रुतां करोति स भवति अकारण द्वेषी, परितोषयिष्यति अर्थात प्रसन्नं करिष्यति। अधुना अन्वयं पश्यामः। यह निमित्तम उद्दिश्य ही प्रकुप्यति सह तस्य अपगमे ध्रुवं प्रसीदति यस्य तु वै अकारण द्वेषी मनः तं जनं कथं परितोषयिष्यति। अर्थात यह कोऽपि जनः किमपि कारणम् उद्दिश्य यदि क्रोधं करोति, यदि असंतुष्टः भवति तर्हि स जनः तस्य कारणस्य दूरी जाते अपगमे ध्रुवं निश्चयेन प्रसन्नः भवति, सन्तुष्टः भवति। परन्तु यस्य मानवस्य मनः अकारणद्वेषी भवति, कारणं विनेव यदि स क्रोधं करोति, यदि यस्य कस्यापि एतादृशं मनः भवति तं जनं कोऽपि परितोषयितुं न शक्नोति, कोऽपि तं जनं संतुष्टं कर्तुं न शक्नोति। अर्थात जो किसी कारण को उद्देश्य करके यानी किसी कारण से ही क्रोध करता है और उस कारण के दूर हो जाने पर निश्चित रूप से वह प्रसन्न हो जाता है। जो व्यक्ति यदि किसी कारण से नाराज होता है तो वह उस कारण के दूर हो जाने पर प्रसन्न भी हो जाता है, खुश भी हो जाता है। परंतु इसके विपरीत जिस व्यक्ति का मन अकारण द्वेषी होता है, अर्थात बिना कारण ही क्रोध करने वाला, बिना कारण ही नाराज होने वाला मन होता है, तम जन्म कथम परितोषयिष्यति, उस व्यक्ति को व्यक्ति या कोई भी व्यक्ति कैसे संतुष्ट करेगा, कैसे प्रसन्न करेगा। पुनरेकवारम अस्य अर्थम पश्यन्तु। जो व्यक्ति किसी विशेष कारण से क्रोधित होता है वह उस कारण के दूर हो जाने पर प्रसन्न हो जाता है, परंतु जिसका मन बिना कारण क्रोध अर्थात द्वेष करता है उस व्यक्ति को कैसे प्रसन्न करोगे, अर्थात उसे कभी प्रसन्न नहीं किया जा सकता है। अत्र पश्यन्तु एकः बालकः अस्ति, यः स क्रोधितः अस्ति, अत्यन्तितः स क्रोधितः अस्ति, तस्य मित्रं चिन्तयति, न जाने मम मित्रं किमर्थम् अप्रसन्नः अस्ति। अयं तस्य मित्रं न जानाति यत् अयं किमर्थम् अप्रसन्नः अथवा क्रोधितः अस्ति। कारणं विनेव अयं यदि क्रोधं करोति तर्हि एतं बालकं कोऽपि प्रसन्नं कर्तुं न शक्नोति। प्रश्नान् पश्यन्तु। प्रथमः प्रश्नः अस्ति, यः निमित्तम् उद्दिश्य क्रुध्यति स तस्य अपगमे किं करोति? प्रसीदति। वयमत्र पठितवन्तः प्रसीदति। कीदृशं मनः संतुष्टं न भवति? कैसा मन संतुष्ट नहीं होता है? अकारण द्वेषी। कारणं विना एव यह द्वेषं करोति तत् मनः कदापि संतुष्टं न भवति। निश्चयेन इत्यर्थक अव्ययपदं किम्? अस्मिन् श्लोके तत् अव्ययपदं चिनुत यस्य अर्थः भवति निश्चयेन, तर्हि ध्रुवम् इति अव्ययपदम् अस्ति यस्य अर्थः भवति निश्चयेन हि। प्रसीदति इति क्रियापदस्य विलोम क्रियापदं किम्? प्रसीदति इति क्रियापदस्य विलोम क्रियापदम् अस्ति प्रकुप्यति। प्रकुप्यति प्रसीदति इति परस्परं विलोम पदम् अस्ति।
छात्राः अद्य वयम् एतावत् पर्यन्तम् एव पठिष्यामः। पुनः अवशिष्टानि श्लोकानि आदाय उपस्थितः भविष्यामः। भवेत् तावत् शुभं मङ्गलम्। धन्यवादः।